सह कुटुम्बस्य यजमानस्य आवाजनस्य नानाभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या अंगग्रहवशात् दुष्टग्रहवशात् भावग्रहवशात् पीडितग्रहवशात् पक्षग्रहवशात् वेदग्रहवशात् ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यंत आनुकूल्यता शुभ एकादशस्थल प्राप्त्यर्थम् अस्य यजमानस्य संकल्पितानां गोत्रेभ्यः नानाभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या कायिक वाचिक मानसिक सांसर्गिक चतुर्विध पादक दुर्तक्षय द्वारा धर्मार्थ काम्य मोक्ष चतुर्विध फलभूषार्थ सिद्ध्यर्थम इष्ट काम्यार्थ सिद्ध्यर्थम विशेषतः यजमानस्य संकल्पितानां गोत्रेभ्यः नानाभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या यजमानस्य इह जन्मनि जन्मान्तरेषु बाल्य यौवन कौमार वार्धकेषु जाग्रत्स्वप्न सुषुप्त अवस्थि रस प्रकाशे च ज्ञानतः अज्ञानतस्य मया कृत समस्त दुर्तक्षे द्वारा ऐहिक वांछित सुखभोग पूर्वक दैवहित संपूर्ण आयुष्य आरोग्यता सिद्ध्यर्थं यजमानस्य जन्मलग्नात् न सकल जातक अनुसारेण आदित्यादि नवानां ग्रहाणां मध्ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तैस्तैः संसूच्यमाना सर्वारिष्ट निवारणार्थं सह कुटुम्बस्य शरीरे शुक्लादि सप्तधातुभ्यः दोषत्रय जनित सर्वरोग निवारणार्थं शरीर दृढत्व सिद्ध्यर्थं आध्यात्मिक आदिदैविक आदिभौतिक भौमांतरिक्ष दिव्य महोत्पाद दर्शन दुःस्वप्न दुःशकुन अदृश्य दर्शन संभवित सर्वारिष्ट निवारणार्थं मम सह कुटुम्बानां आयुष्य अभिवृद्ध्यर्थं शत्रु प्रभृति क्रियमाण करिष्यमाण मंत्र यंत्र तंत्र शल्य विषमूलिक चूर्ण प्रयोगादि अभिचारिक क्रियादि जनित सर्वोपद्रव दुरित शमनार्थं मम गृहे महालक्ष्मी स्थैर्य द्वारा महादैश्वर्य विशिष्ट समस्त भोग अनुभव सिद्ध्यर्थं सर्व अपमृत्यु परिहारार्थं धन धान्य वस्त्राभरण स्वर्ण रजित गृहोपकरण दासी जन वाहन भाण्डाराद्भिः अभिवृद्ध्यर्थं धर्म विरोधेन नष्टद्रव्य नष्टराज्य प्राप्ति द्वारा नूतन द्रव्य नूतन राज्य प्राप्त्यर्थं वेदोक्त पुत्र पौत्र अभिवृद्धि अच्छिन्न संतति वृद्धि प्राप्ति द्वारा ऋणत्रय विमुक्त्यर्थं सर्व संपत् समृद्ध्यर्थं गंगादि पुण्य नदी स्नान फलसिद्ध्यर्थं बदरिकादि अरण्यादि पुण्यक्षेत्र संदर्शन फलसिद्ध्यर्थं अष्टादश पुराण श्रवण पठन फलसिद्ध्यर्थं भक्ति ज्ञान वैराग्यता सिद्ध्यर्थं देहांत मणिद्वीप लोक प्राप्त्यर्थं अखिलांड कोटि ब्रह्मांड नायक सच्चिदानंद स्वरूपिणी महाकाली महालक्ष्मी महासरस्वती चंडी नवाक्षरी ललिता बाला
త్రిపురసుందరి దేవత వనదుర్గ పంచదశి మహాత్రిపురసుందరి దేవత సహిత వారాహి దేవత అనుగ్రహ సిద్ధ్యర్థం బగలాముఖి దేవత అనుగ్రహ సిద్ధ్యర్థం ప్రత్యంగిర పరమేశ్వరి దేవత పరిపూర్ణ అనుగ్రహ సిద్ధ్యర్థం సర్వ అపమృత్యు పరిహార ద్వారా ఇహ జన్మని జన్మాంతరేషు కృత జ్ఞానతః అజ్ఞానతస్య గోసర్ప బ్రాహ్మణ దేవత వ్యతిక్రమణ నింద దూషణ తాడన జనిత సకల పాప పరిహారార్థం ఆగామి సంచిత ప్రారబ్ధ కర్మ నివారణార్థం ఇష్టదేవత కులదేవత అనుగ్రహ సిద్ధ్యర్థం సర్వ దోష పరిహారార్థం మహాగణపతి లక్ష్మీ గణపతి దేవత సహిత బృహత్వారాహి దేవత ప్రత్యంగిర బగలాముఖి దేవత సహిత ధూమావతి దేవత మృత్యుంజయ రాజశ్యామల దేవత సహిత మృత్యుంజయ శ్రీరుద్ర దేవత శనీశ్వర గ్రహ దేవత కాలభైరవ స్వామి దేవత పరిపూర్ణ అనుగ్రహ సిద్ధ్యర్థం తత్తద్దేవత పూజాఖ్యం హవనాఖ్యం కర్మ కరిష్యమానః ఆదౌ నిర్విఘ్నేన పరిసమ అవాప్తి అర్థం మహాగణపతి పూజనం కరిష్యే. మహాగణపతి పూజనం కరిష్యే. ఓం తరః కలశారాధనం కరిష్యే. కలశం గంధపుష్పాక్షైరభ్యర్చ్య ఓం కలహస్యముఖేవిష్టకంఠే రుద్రమాసదః మూలే తత్ర బ్రహ్మ మధ్యే మాతృనాసదః అక్షౌరదాగర సర్వే రప్తదీపాసుందర ఋగ్వేదర్వేద సామవేద ఖైర్వణః అంగై సహిత సర్వే కలశానవాధదాః ఆ కలశే చ దావతే పవిత్రే ప్రహిచ్చరే హృదయరజ్ఞే చ వర్ధరే భవ ఇది గంధర్వమిష్య భూతాన్యాప ప్రాణావాప పదవాప మృతమాప సమ్రాడాప విరాడాప సరాడాపశ్చందాగస్య భోజ్యోతిగస్య భోశ్యాప సత్యపాప సర్వా దేవతా పవోర్భవస్రా భవ గంగే జమనే చైవ గోదావరి సరస్వతి నర్మదే సింధు కావేరీ జలేస్మిన్ సన్నిధిం కరో కావేరీ తుంగభద్రాజాక్షవేణ్యాచ గౌతమి భాగీరథీ ఇత్యాదాః పంచంగా ప్రకీర్తితాః ఆయాంతో మహాగణపతి పూజార్థం దుర్దక్షకారకాః కలశోదకేన పూజాద్రవ్యాన్ని సంప్రోక్ష్య దేవమాత్మానో సంప్రోక్ష్య. ఓం తరః ధ్యానం గణానాం త్వా గణపతిం అవామహే కవిం కవీనాముపమశ్రవస్తమో జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోదవేసేధాతనో మహాగణపతిం సాంగం సాయుధం దవాహనం సరగ్ని పత్ని పుత్రవాదమేత శ్రీ మహాగణపతి దేవతామావాహయామి స్థాపయామి పూజయామి. వాగీషాద్యాస్సు మనసః సర్వార్థానా ప్రక్రవే ఎన్నత్వా కృతకృత్యాస్తు తన్నమామి గజానన. మహాగణపతయే నమః. అసనీతే పునరస్సాచక్షప్ర ప్రాణమిహనో దేవకస్య మధురముచ్చరందవనదేవ నడయాన స్వస్తి. అమృతం వై ప్రాణ అమృతమాప ప్రాణ నివేదాస్థానక్వైదే స్వామిన్ సర్వజగన్నాథ యావత్ పూజావదానక తావత్ నంది వావే నాలింగే బింబే సనదింగరో. మహాగణపతయే నమః. స్థిరో భవ వరదో భవ సమకో భవ సుప్రన్నో భవ స్థిరాసనం కరో. మహాగణపతయే నమః. ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆవాహనం సమర్పయామి. నవరత్నగదిత హేమసింహాసనార్థం అక్షరాన్ సమర్పయామి. పాదయోః పాద్యం సమర్పయామి. హస్తయోః అర్ఘ్యం సమర్పయామి. ముఖే ఆచమనీయం సమర్పయామి. స్నపయామి. ఆపోహిష్టామయో భవస్థానవోర్ధేరాధన మహేరణ చక్షరే యోవశవరభవహస్తస్య బాధేదేనః ఉషరేరవ మాతరః తస్సారంగమామవయస్సక్షాజన్నదా వేదాచరः. మహాగణపతయే నమః. శుద్ధోదకస్నానం సమర్పయామి. నానాంతర ఆచమనీయం సమర్పయామి. వస్త్ర వివస్త్రాసవదనాన్నిర్హావితేనోదక పూజమానః అవేంద్రాక్తవరణ్యావిశ్వాన్నద్రో దేవసోమ. మహాగణపతయే నమః. వస్త్రయజ్ఞం సమర్పయామి. యజ్ఞోప
वेदं परमं पवित्रं प्रजापतेर्य सहनं पुरस्ताद आयुष्यमग्रमृतमञ्जरभ्रं यज्ञोपवीतमलमस्तेजः महागणपतये नमः यज्ञोपवीतार्थम् अक्षरान् समर्पयामि गन्धद्वारान्तराधरनित्यपुष्टाङ्गरेशनीम् ईश्वरेको सर्वभूतानां तामिहोपक्वये श्रिय महागणपतये नमः दिव्यश्रीचन्दनं समर्पयामि आयने देवरायने दुर्वारोहन्तपुष्यनेः राष्ट्रपुण्डरीकानभद्रस्य ग्रहाय मे अलङ्करणार्थं हरिद्रादि कुङ्कुमलेपनं समर्पयामि पुष्पैः पूजयामि अक्षरैः पूजयामि ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णिकाय नमः ओं लम्बोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं गणाधिपाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं बालचन्द्राय नमः ओं गजाननाय नमः ओं वक्रतुण्डाय नमः ओं शूर्पकर्णाय नमः ओं हिरम्बाय नमः ओं स्कन्दपूर्वजाय नमः ओं सर्वसिद्धिप्रदायकाय नमः महागणपतये नमः नानाविध परिमलपत्रपुष्पाक्षरान् समर्पयामि धूपं बलाय नमः धूपं मनस्सच्चरवैदेव्यै नानागन्धैर्धरेत आग्रह सर्वदेवानां धूपोऽयं प्रकृष्यतां महागणपतये नमः धूपम् आग्रापयामि दीपं साचन्द्रवर्तं व्यक्तवन्दनाय तम्रिय गृहानमङ्गलं दीपं त्रैलोक्यनिरावः वक्ष्यादीपं रेष्याम देवाय परमात्रे त्राहिमानरक घोरा दिव्य ज्योतिर्नमोऽस्ते दीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि नैवेद्यम् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यार्थं त्वा सत्येन परिहिञ्जामि अमृतमस्तुते स्वाहा महागणपतये नमः अवसरार्थं दाडिमी फलसहिता काश्मीरफलानि वेदयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं यानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि आचमनीयं समर्पयामि ताम्बूलं पुगीफलेशकर्पूरै नागवल्लीतलेत मुक्ताचूर्णतमायुक्तं ताम्बूलं प्रतिगृह्यतां महागणपतये नमः ताम्बूलं समर्पयामि शुद्ध आचमनीयं समर्पयामि नीराजनो ओं हिरण्यपात्रमर पौर्णन्दरादे रव्यरानेति एकदा ब्रह्मणोपहरति एकदैव यजमान आयुस्तेज ददाति घृतवर्चशास्त्रे कर्पूरशकलैः सदा नीराजनं मया दत्तं गृहाण गणनायक मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्ष मङ्गलानां च मङ्गल नीराजनं दर्शयामि नीराजनान्तरम् आचमनीयं समर्पयामि नमस्करोमि रक्षां धारयामि नमः पार्वतीपतये हर हर महादेव हर गजानन महाराज की जय सबकस्य ग्रन्थस्य कपिलो गजकर्णिकः लम्बोदरस्य विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशेता नामानि यः पठे शनियाडवे विद्यारम्भे बाहे जप्रवे नैर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्य न जायते तत्परोधाय वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात् महागणपतये नमः पादारविन्दयोः दिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तर्गतानि च तानि तानि प्रयक्षन्ते प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापरम्भवः त्राहि मां रमया देव शरणागतवत्सल अन्यथा शरण्नास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिप महागणपतये नमः प्रदक्षिणनमस्कारान् समर्पयामि चित्रमाच्छादयामि चामरेण बीजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि समस्तराजोपचारः शक्त्योपचार भक्त्योपचार पूजा समर्पयामि यस्य सुरुच्चाद्रामोक्षरवः पूजा क्रियाज योनन्दम्बोधायाते सज्जो वन्दे तमच्चनो मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजितं त्वया देव परिपूर्णन्तरस्रे अनया ध्यानावाहन षोडशोपचारपूजनेन भगवान् सर्वात्मन् श्री महागणपतिदेवता सुप्रीता सुप्रसन्ना वरदा भवतो उत्तरे शुभकर्मण्यविघ्नमस्ति भवन्तो प्रवन्तो उत्तरे शुभकर्मण्यविघ्नमस्तु महागणाधिप्रसादं शिरसा गृह्णामि सहस्रपरमा देवी शतमूलाधुराङ्गरा सर्वकं हृदमे पापं दुर्वादश प्रणाशने यज्ञेन यज्ञमेन्द्रेवास्तान्द्रमानः शतमानं भवति शताय पुरुष शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति यज्ञेन यज्ञमेन्द्रेवास्तान्द्रमानः प्रथमान्याधन्ना ते हनाकं महिमानस्सरन्ते यत्र पूर्वे सार्जासन्तरेवाः आवाहितं महागणपतिं यथास्थानं प्रवेशयामि
शोभनार्थे क्षेमाय पुनरागमनाय च आवाहन न जानामि न जाना विसर्जन पूजान् विधिं न जानामि क्षमस्व गणनायकः महागणपतये नमः प्रदक्षिणापराध नमस्कारान् समर्पयामि इंद्रभवस्य सर्वमेतनेभ्यः अस्माकमस्य केवलः अदेवता प्रत्यदेवता देवता बृहस्पतिग्रह उत्तरदिग्भागे बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि ओम शुक्रन्ते अन्यत्र गतन्ते अन्यत्र हिरोपे हरि इतर्वादि ईशाहिमायावतस्रावत्राय वदन्नेरात्रस्तो ग्राणे मातनापत्ने महाश्रव नाट्यस्या वरञ्जनसावरदेवते इंद्रवनत यवाय ददानादेव सरस्य तव प्रणीतवकर्मन्नाय वादन्ति कवयस्य ज्ञाः ओम रोत्थवस्वः प्राक्तिग्भागे पञ्चकोणाकारणे शुक्रग्रहमावाहयामि स्थापयामि पूजयामि ओम जमक्यरक्तविस्करच्छन्नस्तवरदोर्याः संवादवात्रभावस्थितः यमाय समगामतनते यमायजताभिः यमगमहे यज्ञवच्चरज्ञोतरङ्गितः प्रजापतेरत्तरेतान्यन्याविश्वा जातान् प्रदान बभूव यत्कामास्य होमस्सन्नः सवेकस्यां देवरयिनाम् ओम मूर्धवस्वः देवता प्रत्यदेवता देवता सूर्यग्रहस्य वस्यवतिभागे धनुराकारण्डे शनैश्वरग्रहमावाहयामि स्थापयामि पूजयामि ओम बृहत्काराहिते ओम ह्रीं ओम धूम धूमावत्यै स्वाहा धूमावती देवता मावाहयामि स्थापयामि पूजयामि ओम जूम ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् कालभैरव देवता आवाहयामि स्थापयामि पूजयामि कालभैरव देवता आवाहयामि स्थापयामि पूजयामि ओम अच्छस्वच्छारविन्दस्थितिरुभयकराङ्कस्थितं पूर्णकुम्भं द्वाभ्यां वेदाक्षमाले निजकरकमलाभ्यां घटौ नित्यपूर्णा द्वाभ्यां तौ च स्रवन्तौ शिरसि शिशिकला बन्धुरे प्लावयन्तौ देहं देवो दधानः प्रतिशतु विशदा कल्पजातः श्रियं नः महामृत्युंजय देवतामावाहयामि स्थापयामि पूजयामि देवतामावाहयामि स्थापयामि पूजयामि प्रत्यंगिर అయిపోయిందమ్మా బగళాముఖి రాజశ్యామల ओम ह्रीं रोष्ठानावाजं मुखं पदं सम्भेरकाङ्गिले बुद्धिविनादयः ह्रीं ओम स्वाहा मगलामुखी देवतामावाहयामि स्थापयामि पूजयामि मण्डपस्थापने सर्वेभ्यो देवेषु आद्यमधिसृत्य जलता तन्नेनादो गाविन्यादीप्य आद्ये प्रतिबलीकृत्य वेदभाग्रैः प्रच्छिद्य प्रक्षाल्य प्रच्छस्य आद्ये प्रास्य आद्यस्थाल्य त्रिपरे कृत्वा मम विश्वस्तेर्या चर्मद्या द्रवदाय अविगार्य हविप्रत्यविगारयति ओम गणानान्त्वा गणपतिं नमामहे कविं कवीनामवस्त्रस्तव ज्येष्ठराजं ब्रह्मणस्सरा आनश्वन्नन्नोदयसेरदादन श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदा सर्वजनमे ब्रह्मणे स्वाहा श्री लक्ष्मी गणपतये नमः ओम आर्या अविप्रत्यविगारयति ओम ओम ऐं ग्लौं ऐं ओं नमो ते वार्ताले वाराहि वराहमुखी ऐं ग्लौं ऐं वन्दे नमः नन्दे नमः रम्भे नमः मोहे नमः स्तम्भे नमः ऐं ग्लौं ऐं सर्वदुष्टवस्त्राणां सर्वैः सर्ववाक्यश्चनमोगदेक्वा समनं गुरो शीघ्रमस्य गुरुगुरो ऐं ग्लौं ऐं दह ओं स्वाहा वाराहि देवताय इमानि नमः बगलामुखी देवताय इमानि नमः अस्वस्तेर्य चर्मद्या द्रवदाय अभिगार्य हविप्रत्यविगारयति ओम ఇంకోటి అన్నారు రాజశ్యామ బావా ధూమవతి ప్రత్యంగిర ओम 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 राजश्यामल ओम ऐं ह्रीं ऐं क्लीं सौः राजमातङ्गेश्वर्यै स्वाहा राजश्यामला देवताय इमानि नमः तस्वस्तेर्य चर्मद्या द्रवदाय अभिगार्य हविप्रत्यविगारयति नमः तस्वस्तेर्य चर्मद्या द्रवदाय अभिगार्य हविप्रत्यविगारयति ओम असव्यस्ताम्रो रणवधवप्रस्मङ्गलः ये देवागौ रुद्रावत ऋक्षस्य दारा श्रवै शागौ येनैमहो तदव्यवदर्पैलग्रीवाविलोहितः उदैनं गोपादरसन्नदरसन्नदः आर्यः उदैनं विश्वाभूतान्दष्टमुलयातेन स्वाहा आदित्यात्मने श्रीरुद्राय इदं नमः तस्वस्तेर्य चर्मद्या द्रवदाय अभिगार्य हविप्रत्यविगारयति ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा श्री महालक्ष्म्याय नमः ओम शनैश्वर ओम कालभैरवाय नमः कालाय कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा
कालभैरवाय नमः ओम आदित्याय रोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः ओम चमग्निरग्नविस्करच्छन्नस्तवृदोर्यः संवादो मात्रभावस्यथ स्वाहा शरीश्वरग्रहाय इमानि नमः तोक भी निलबెట్టాము इदोपदेशं प्रदानाते नमः नामस्वस्तम ज्येष्ठराजं ब्रह्मणः आनशन्नाथवेशेराजगस्वाहा विधिनान्त्वानिदवरिगमहवामहे कविङ्गवेनावस्रवस्तव ज्येष्ठराजं ब्रह्मणः आनशन्नाथवेशेराजगस्वाहा ओम कवीनान्त्वा कववदिगमहवामहे कविङ्गवेनावस्रवस्तव ज्येष्ठराजं ब्रह्मणः आनशन्नाथवेशेराजगस्वाहा ओम प्रियानान्त्वा प्रियवदिगमहवामहे कविङ्गवेनावस्रवस्तव ज्येष्ठराजं ब्रह्मणः आनशन्नाथवेशेराजगस्वाहा ओम नमस्ते गणपते तमेव प्रत्यक्षं दत्तमदे तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खलुजं ब्रह्मासि ओ साक्षादात्मानं स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये नमः सर्वधर्मेरवाणय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये नमः सर्वधर्मेरवाणय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये नमः सर्वधर्मेरवाणय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये नमः सर्वधर्मेरवाणय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये नमः सर्वधर्मेरवाणय स्वाहा ओम गणपतये सर्वधर्मेरवाणय स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये सर्वधर्मेरवाणय वदन्ताय वन्दे श्रीं ह्रीं क्लीं सर्वधर्मं रक्षाधरलक्ष्मी प्रदाधरवदिग्रहाय ह्रौं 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 मां क्लीं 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 वदाङ्गलाभ्यान्नकलानमो यजमानस्यवरमानय नमः या क्लीं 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 सकलविधानवानं करवरं रं ह्रां ह्रीं ह्रौं क्षं सकलभूतप्रेतविचारवत्तब्रह्मराक्षिणी मोहिनी योनि चतुष्षष्टिविज्ञाने सकलभूतवेदाग्रहाग्निदाग्निदन्दनं करवरो ह्रौं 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 सकलचौरवैर्निवारय ठं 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 शत्रुमण्डलं स्तम्भय स्तम्भय ग्लौं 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 सकलविघ्नान् विध्वंसय सौं श्रीं विद्यमानस्य मनोरथं सारय सारय ओं श्रीं ह्रीं क्लीं श्री महागणपतये कुंभर स्वाहा चतुर्दशाहा ఇప్పుడు శనేశ్వర హోమం జరుగుతుందండి ओम शमग्निरग्निभिस्करच्छन्नस्तपदसूर्यः शम्बातो वात्परपापस्विधः स्वाहा ओम शमग्निरग्निभिस्करच्छन्नस्तपदसूर्यः शम्बातो वात्परपापस्विधः स्वाहा सूर्यः शम्बातो वात्परपापस्विधः स्वाहा ओम शमग्निरग्निभिस्करच्छन्नस्तपदसूर्यः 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 शम्बातो वात्परपापस्विधः स्वाहा छन्नस्तपदसूर्यः शम्बातो वात्परपापस्विधः स्वाहा ये अंतरिक्षे ये दिविदेभ्यः सर्पेभ्यो नमः स्वाहा प्रत्यदेवता सहित उग्रह नमः एतं गृह्णन्न केतवेपेशो मर्यापेशसे समशद्भिरजाय धा स्वाहा सचित्रचित्रं चर्यन्तमस्मै चित्रक्षत्रचित्रतमं वयोधां चन्द्रं रयं परवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते युवस्व स्वाहा ब्रह्मा देवानां पदवेः कवीनां ऋषिर्विप्राणां महिषो मृगाणां सेनो रुद्रानागुस्वधिर्वनानागुं सोमः पवित्रमत्येतिरेभन् स्वाहा सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः स्वाहा अनेन आदित्यादि नवग्रह देवताय भगवान् सर्वात्मकः ईश्वरग्रहेण सर्वात्मकः सर्वयज्ञेश्वरातो यज्ञेश्वरार्पणमस्तु अस्य यजमानस्य संकल्पितनाना गोत्रेभ्यः नानानामभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या उद्योगमूले व्यापारमूले व्यवहारमूले समस्त शत्रुपीडापरिहारार्थं
కోర్టు న్యాయవాద విషయ అనుకూల తీర్పు సిద్ధ్యర్థం సమస్త శత్రు పరాజయత సిద్ధ్యర్థం వ్యాపారేషు సమస్త నరదృష్టి నరఘోష నష్టద్రవ్య లాభ ప్రాప్త్యర్థం బ్రాహ్మణముఖేన చ దశమహావిద్యా మధ్యే బగళాముఖీ హోమాఖ్యం యథాశక్తి హవనాఖ్యం కర్మ కరిష్యే కర్మ కరిష్యే ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ వినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం లైం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం హ్రీం బగళాముఖీ ధర్మధిష్టానం వాజన్మకం పదం స్తంభే రిక్వాంగిలే బుద్ధివినాదయ హ్రీం ఓం స్వాహ స్వాహ ఓం అనేన బగళాముఖీ హోమేన భగవాన్ సర్వాత్మా శ్రీ ఏకేశ్వర సుప్రీనాథ ఏకేశ్వరార్పణమస్తు తరః బృహద్వారాహి మూలమంత్ర హవనే వినియోగః అస్య యజమానస్య సంకల్పితనా గోత్రేభ్యః నానానామభ్యః కుమారస్య కుమార్యాః జన్మజాతకరీత్యా అపమృత్యు భయదోష నివారణార్థం సర్వవిధ ఆనంద యోగ్యతాబల సిద్ధ్యర్థం వ్యాళమృత్యు అపమృత్యు భయదోష నివారణార్థం వారాహి హవనాఖ్యం అన్యోన్య బ్రాహ్మణ సహాయన వారాహి హవనాఖ్యం కర్మ కరిష్యే ఓం ఐం గ్లౌం ఐం ఓం నమో తే వార్తాలే వార్తాలే వారాహి వారాహి వరాహముఖే వరాహముఖే ఐం గ్లౌం ఐం వందే నందే నమః జంభే జంభే నమః మోహే మోహే నమః స్తంభే స్తంభే నమః ఐం గ్లౌం ఐం ధర్మదష్టవష్టారాం సర్వేషాం సర్వవాక్యక్షరముఖగతే స్తంభనం కరో శీఘ్రం వశ్యం కరో ఐం గ్లౌం ఐం టహ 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 ఓం స్వాహ స్వాహ ఓం ఐం గ్లౌం ఐం ఓం నమో తే వార్తాలే వార్తాలే వారాహి వారాహి వరాహముఖే వరాహముఖే ఐం గ్లౌం ఐం వందే నందే నమః जंभे जंभे नमः मोहे मोहे नमः स्तंभे स्तंभे नमः ऐं ग्लौं ऐं सर्वदष्टवस्तारां सर्वेषां सर्ववाक्यक्षरमुखगते स्तंभनं करो शीघ्रं वश्यं करो ऐं ग्लौं ऐं टह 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 ओं स्वाहा स्वाहा ओम ऐं ग्लौं ऐं ओं नमो ते वार्ताले वार्ताले वाराहि वाराहि वराहमुखी वराहमुखी ऐं ग्लौं ऐं वन्दे नमः रन्दे रन्दे नमः जंभे जंभे नमः मोहे मोहे नमः स्तंभे स्तंभे नमः ऐं ग्लौं ऐं सर्वदष्टवष्टानां सर्वेषां सर्ववाक्यक्षरमुखगते स्तंभनं करो शीघ्रं वश्यं करो ऐं ग्लौं ऐं टह टह ओं स्वाहा स्वाहा ओम ऐं ग्लौं ऐं मोहे मोहे नमः स्तंभे स्तंभे नमः ऐं ग्लौं ऐं सर्वदष्टवष्टानां सर्वेषां सर्ववाक्यक्षरमुखगते स्तंभनं करो शीघ्रं वश्यं करो ऐं ग्लौं ऐं टह टह ओं स्वाहा स्वाहा ओम ऐं ग्लौं ऐं ओं नमो भगवते वार्ताले वार्ताले वाराहि वाराहि वराहमुखी वराहमुखी ऐं ग्लौं ऐं वन्दे नमः रुद्धे रुद्धे नमः जंभे जंभे नमः मोहे मोहे नमः स्तंभे स्तंभे नमः ऐं ग्लौं ऐं सर्वदष्टवष्टानां सर्वेषां सर्ववाक्यक्षरमुखगते स्तंभनं करो शीघ्रं वश्यं करो ऐं ग्लौं ऐं टह टह ओं स्वाहा स्वाहा ओम ऐं ग्लौं ऐं ओं नमो ते वार्ताले वार्ताले वाराहि वाराहि वराहमुखे वराहमुखे ऐं ग्लौं ऐं वन्दे नमः रुद्धे रुद्धे नमः जंभे जंभे नमः मोहे मोहे नमः स्तंभे स्तंभे नमः ऐं ग्लौं ऐं सर्वदष्टवष्टानां सर्वेषां सर्ववाक्यक्षरमुखगते स्तंभनं करो शीघ्रं वश्यं करो ऐं ग्लौं ऐं टह टह ओं स्वाहा स्वाहा अनेन बृहद्वाराहि मूलमन्त्र यथाशक्ति मूलमन्त्र होमेन भगवान् सर्वात्मनं श्री यज्ञपुरुषस्वप्रेणाथ यज्ञेश्वरार्पणमस्तु ततः अस्य यजमानस्य संकल्पितानां गोत्रेभ्यः नानानामभ्यः कालपुरुष
अनुग्रह सिद्ध्यर्थं कालभैरव अनुग्रह प्रसाद सिद्ध्यर्थं ब्राह्मण मुखेन च कालभैरव हवनाख्यं कर्म करिष्ये। ओम तदः कालभैरव हवनं करिष्ये। ओम जूम सह कालभैरवाय नमः स्वाहा स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात्। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। ओम कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरवः प्रचोदयात् स्वाहा। यथाशक्ति कालभैरव होमेन भगवान् सर्वात्मं श्री यज्ञेश्वर सुप्रीनाथ यज्ञेश्वरार्पणमस्तु तदः। मृत्युञ्जय हवनं धूमावति अस्य यजमानस्य संकल्पितानां गोत्रेभ्यः नानानामभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या सकलकार्यदिग्विजयता सिद्ध्यर्थं सकलशत्रु पराजया सिद्ध्यर्थं सकलप्रयोग निरहरणार्थं क्षुद्रप्रयोग वार्ताळी प्रयोग कूष्माण्ड प्रयोग निरहरणार्थं ब्राह्मणमुखेन च धूमवती हवनाख्यं कर्म करिष्ये। ओम कर्म करिष्ये। ओम धूमावती देवता हवनं करिष्ये। ओम धूम धूमावत्यै स्वाहा। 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 धूमवती హోమం చూసారా? ధూమవతి హోమం చేస్తుంటే మొత్తం నల్లగా పొగ ఎలా ఆవరించి ఉందో. ओम धूम धूमावत्यै स्वाहा। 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 మిగతా హోమాలు చేస్తుంటే ఇంత ధూమం ఇంత పొగ రాదు, నల్లటి పొగ. కానీ ఈ ధూమవతి హోమం చేస్తుంటేనే నల్లటి పొగ వచ్చింది. ఇది సరైనటువంటి విధానంలో జరుగుతున్నటువంటి హోమం అని గుర్తించాలి. ओम धूम धूमावत्यै स्वाहा। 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 ओम धूम धूमावत्यै स्वाहा।
ఓం ధూం ధూమావత్యై స్వాహా ధూమావత్యై దేవతాయ ఇమాని నమః होमेन भगवान् सर्वात्मकः यज्ञेश्वरातो यज्ञेश्वरार्पणमस्तु। धूमवती राजश्यामल अस्य यजमानस्य संकल्पितनाना गोत्रेभ्यः नाननामभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या उद्योगविषये समस्त उन्नत अधिकारयोग्यता सिद्ध्यर्थं निरुद्योग विषये उद्योग प्राप्यता सिद्ध्यर्थं पदवी विषये अधिकारयोग्यता बल सिद्ध्यर्थं व्यापार मूले वृत्तिमूले व्यवहार मूले समस्तविध प्रतिबंधक दोष निवृत्ति द्वारा शीघ्रमेव उन्नत लक्ष्मी अनुग्रह प्राप्त्यर्थम अधिकारयोग्यता बल सिद्ध्यर्थम ब्राह्मण मुखेन च राजश्यामला होमाख्यं कर्म करिष्ये। ओम ओम ऐं ह्रीं श्रीं ऐं क्लीं सौ नमो ते राजमातंगेश्वरी सर्वजनमो सन्नजनमो ధూమవతి హోమం అయిపోగానే ఎల్లగా నల్లటి పొగ కమ్ముకుందో सर्वश्री प्रजवशंकरे सर्वदुष्टवशंकरे सर्वसत्त्ववशंकरे सर्वलोकवशंकरे నల్లటి హోమం నల్లటి सर्वजनम में वरमानय स्वाहा सौख्य सौक्लीं ऐं ओम ऐं ह्रीं श्रीं स्वाहा ओम ऐं क्लीं सौः ओम नमो ते राजमातंगेश्वरी स्वाहा ओम ऐं ह्रीं श्रीं ऐं क्लीं सौः राजमाता ओम नमो ते राजमातंगेश्वरी स्वाहा स्वाहा। చూడండి ధూమవతి హోమం అయిపోగానే ఇల్లంతా అనగా హోమం చేసే ప్రాంగణం అంతా నల్లటి ధూమముతో నిండిపోయింది। ओम ऐं ह्रीं श्रीं ऐं क्लीं सौः ओम नमो ते राजमातंगेश्वर्यै स्वाहा स्वाहा। ओम ऐं ह्रीं श्रीं ऐं क्लीं सौः ओम नमो भगवते श्रीराजमातंगेश्वरी सर्वजनमनोहारिणी सर्वमुखरंजने ओम सर्वराजवशंकरे सर्वस्त्री पुरुषवशंकरे सर्वसत्त्ववशंकरे सर्वदुष्टमृगवशंकरे सर्वलोकवशंकरे अमुकं मे श्री अभीष्टं मे सर्वजनं मे वनमानय स्वाहा सौ क्लीं नम ऐं क्लीं ऐं ऐं श्रीं ह्रीं ऐं स्वाहा। श्री माता राजमातंगेश्वरी राजश्यामला देव्याय इमानि नमः। अनेन राजश्यामला सहिता राजमातंगेश्वरी होमेन भगवान् सर्वात्मं श्री यज्ञेश्वर सुप्रीनाथ यज्ञेश्वरार्पणमस्तु। ततः अस्य यजमानस्य संकल्पितनाना गोत्रेभ्यः नाननामभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या अपमृत्युभयदोषनिवारणार्थं पादादिनखशिखपर्यन्तं समस्त अवयवेषु शरीर आरोग्यता दृढ़ आरोग्यता सिद्ध्यर्थं ब्राह्मणमुखेन च यथाशक्ति मृत्युंजय हवनाख्यं कर्म करिष्ये। ओम अच्छस्वच्छारविन्दस्थितिरुभयकराङ्कस्थितं पूर्णकुम्भं द्वाभ्यां वेदाक्षमाले निजकर कमलाभ्यां घटौ नित्यपूर्णा द्वाभ्यां तौ च स्रवन्तौ शिरसि शशिकला बन्धुरे प्लावयन्तौ देहं देवो दधानः प्रदिशतु विशदा कल्पजातः श्रियं नः मृत्युंजय देवताय इमं नमः। ओम भोर्भुवस्वः त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेमामृतात् स्वाहा। ओम भोर्भुवस्वः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेमामृतात् स्वाहा। ओम भोर्भुवस्वः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेमामृतात् स्वाहा। ओम भोर्भुवस्वः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेमामृतात् स्वाहा। ओम भोर्भुवस्वः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेमामृतात् स्वाहा। ओम भोर्भुवस्वः स्वाहा। ओम मेरे राष्ट्रमय नंबर रामचंद्र तान्यके समाया सर्वान् वेदामहे मृत्यवे स्वाहा स्वाहा परम मृत्योन्वरैवन्तामे शेषतरो देवयानात् चक्षुष्पदे नदे प्रविमान प्रजाग वेरिजन्मोदविदान् स्वाहा अपैच मृत्युनवदन्नागन्नैव सदा नभयं ग्रहद पर्णान्वनस्यैर्वाविनस्येतां लहि सरदा नस्यैव स्वाहा। मृत्युंजयाय इदं नमः। अनेन मृत्युंजय होमेन भगवान् सर्वात्मं श्री यज्ञेश्वर सुप्रीनाथ यज्ञेश्वरार्पणमस्तु। ततः
अस्य यजमानस्य संकल्पितानां गोत्रेभ्यः नानानामभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या समस्तकार्यदिग्विजययोग्यतासिद्ध्यर्थम् अभिचारिकदोषनिवृत्त्यर्थं समस्तप्रयोगनिवृत्त्यर्थं समस्तशत्रुपराजयादिसिद्ध्यर्थं सकलकार्येषु दिग्विजयतासिद्ध्यर्थम् अपमृत्युभयदोषनिवारणार्थं ब्राह्मणमुखेन च प्रत्यङ्गिरा मूलमन्त्रहवनाख्यं कर्म करिष्ये। ओम ऐं विष्णुमादेवदाश्रमवदने महावीरजलजलज्वालारिक्तेग्रालं श्रे प्रत्यङ्ग्रेक्षं ह्रीं सूर्याच्च नमो नारायणाय सहस्रारं वर्षाः स्वाहा। ओम ऐं विष्णुमादेवदाश्रमवदने महावीरजलजलज्वालारिक्तेग्रालं श्रे प्रत्यङ्ग्रेक्षं ह्रीं सूर्याच्च नमो नारायणाय सहस्रारं वर्षाः स्वाहा। ओम ऐं विष्णुमादेवदाश्रमवदने महावीरजलजलज्वालारिक्तेग्रालं श्रे प्रत्यङ्ग्रेक्षं ह्रीं सूर्याच्च नमो नारायणाय सहस्रारं वर्षाः स्वाहा। ओम ऐं विष्णुमादेवदाश्रमवदने महावीरजलज्वालारिक्तेग्रालं श्रे प्रत्यङ्ग्रेक्षं ह्रीं सूर्याच्च नमो नारायणाय सहस्रारं वर्षाः स्वाहा। ओम ऐं विष्णुमादेवदाश्रमवदने महावीरजलज्वालारिक्तेग्रालं श्रे प्रत्यङ्ग्रेक्षं ह्रीं सूर्याच्च नमो नारायणाय सहस्रारं वर्षाः स्वाहा। करालं श्रे प्रत्यङ्ग्रेक्षं ह्रीं सूर्याच्च नमो नारायणाय सहस्रारं वर्षाः स्वाहा। ओम ह्रीं विष्णुमादेवदाश्रमवदने महावीरजलज्वालारिक्तेग्रालं श्रे प्रत्यङ्ग्रेक्षं ह्रीं सूर्याच्च नमो नारायणाय सहस्रारं वर्षाः स्वाहा। प्रत्यङ्गिरा परमेश्वर्याय इमानि नमः। यदा शक्ति होमेन प्रत्यङ्गिरा होमेन भगवान् सर्वात्मं श्री यज्ञेश्वर सुप्रीनाथ यज्ञेश्वरात्मनमस्तोत्रः। अस्य यजमानस्य संकल्पितानां गोत्रेभ्यः नानानामभ्यः कुमारस्य कुमार्याः जन्मजातकरीत्या शीघ्रमेव पाणिग्रहण अधिकारयोग्यताफलसिद्धिद्वारा अन्योन्य दाम्पत्य सुखजीवन प्राप्त्यर्थं दाम्पत्योः प्रेम अनुराग योग्यताफलसिद्ध्यर्थं दाम्पत्य सुखजीवन प्राप्त्यर्थं ब्राह्मणमुखेन च लक्ष्मी मूलमंत्र संप्रीत लक्ष्मी सूक्त हवनाख्यं कर्म करिष्ये। कर्म करिष्ये। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं श्री महालक्ष्मी नमः स्वाहा। ओम हिरण्यवर्ण अमरणीं सवनतशजां चंद्रां रण्मयीं लक्ष्मीन्द्रवेर ममावह श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं वर्षानहं। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। कांसो अस्मितां हिरण्यं हस्यनाद प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुहतां। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। ओम हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। प्रभासां दिशसाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य दां त्वां वृणे। ओम ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। श्रीं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। आदित्यवर्णाय तपसो दिजातो वनस्पतिस्तव वृक्षोऽध बिल्वः तस्य फलानि तपसा निदन्तमायान्तरायाश्च बाह्या अलक्ष्मीः। ओम ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं
श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः ओम शक्तिपादावलान् जयस्तमन्नासः प्रादुर्भवतास्त्राश्रयस्मिन् कीर्तिमृद्धिं ददातु मे श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः शक्तिवासामलान् ज्येष्ठा लक्ष्मीर्नाशयाम्यहम् अभोधमसमद्धिं च सर्वाण्यन्नदमे गृहात् श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः नित्यपुष्टाङ्गरेषिणीं ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं बद्धमालिनीं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः आद्रां यष्कर्णीं पुष्टिं सुवर्णां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः आद्रां पुष्करणे आद्रां यक्कर्णीं नष्टवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेद ममावः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः तामावः जातवेद लक्ष्मीमवगामिनीं यस्यामिरण्यं प्रभो नङ्गाव दाश्वाश्वानिन्देयम्बरदानः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः यस्य प्रेदा भवत्पादहयादाद्यमन्मः श्रियः पञ्चदश्चन्द्र श्रीकामस्य ददञ्जवेद महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा महालक्ष्म्या इदन्न मम अनेन महालक्ष्मी होमेन भगवान् सर्वात्मान् श्री यज्ञेश्वर सुप्रीनाथ यज्ञेश्वरार्पणमस्तु सर्वत्र शांति भद्रता सिद्ध्यर्थं रुद्रहवनं करिष्ये। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादितः पर्वशो रुद्रहवनेनि योगः सकला श्रीरुद्राजस्य श्रीरुद्रदेवता एका गायत्रीन्द्र अधिष्ठानभवतिस्रपुण्यः सप्तानगो देवच्च श्री सांब सदाशिव प्रीत्यर्थे उमामहेश्वर स्वामी देवता प्रीत्यर्थे रुद्रहवनेनि योगः नमः शम्भवेदाग्न्योत्रान्विष्टामः नमः शङ्कराचार्याः स्कराजोन्नरकाः नमः शिवाजस्त्वाग्ने करदलकरपृष्ठाभ्यां नमः शम्भवेदाग्न्योत्रान्मामयोगेदस्य स्वाहा नमः शङ्कराजमाचार्यकाजमस्कराजोन्नरकाः शिवतराजादर्वकृतादने हस्त्राडभोर्भस्त्रिबन्धः ध्यानम् आपातानवस्तलान्तभवन ब्रह्माण्डमाविस्वरः ज्योतिष्पाटकलिङ्गमूलमेन्तोन्नेन्दवान्दामनेयस्तोकापुत्रोगणमीचमनुजा रुद्रानुभागान् जपं ध्यायेनीं सिद्धये द्रवदा
विप्रोचिन्त्यक्षमं ब्रह्माण्डं व्याप्तदेह परशतैर्मरुजा प्राजमनावदङ्के कन्ये कालाकवर्धा ललितरजगला चण्डगोदण्डहस्तालक्षरुद्रा क्षमादं शम्भवामुत्वेधारुद्रा श्री रुद्रसोत्त प्रकटितो न प्रयच्छन्दलोक्य शान्तवां सिञ्जमेमयस्तमे प्रेञ्जमे कामस्तमे रोमणहस्तमे रुद्रस्तमे प्रियस्तमे वस्त्यस्तमे यदस्तमे भगस्तमे द्रवणिञ्जमे इन्दारमे दत्तारमे क्षेमस्तमे दुरदिष्टमे ऋष्यञ्जमे महस्तमे अमृतस्तमे ज्ञातरञ्जमे सूष्टमे मृदोष्टमे वीरञ्जमे लयस्तमे अर्तञ्जमे अमृतञ्जमे यक्तञ्जमे नामयस्तमे दीवातस्तमे दीर्घः यत्तञ्जमे मित्रञ्जमे भयञ्जमे धनञ्जमे दैनञ्जमे सुधारमे सुधरिञ्जमे स्वाहा ओम नमो भगवते रुद्राय नमः स्वाहा ओम नमस्ते रुद्रमन्योतवल्वे नमः नमस्ते सुमने बाहुभ्यां तवे नमः स्वाहा यादैरभरवाणभवते नमः शिवाद्रव्याढानोदयानन्द्रमणय स्वाहा यादैरुद्रद्रवादनोगरपापगात्रि दयानस्रवानन्दवयाग्रहिन्दावदाग्रे स्वाहा जामशङ्करहिन्दास्तैरवधस्तवे राङ्गरत्राङ्गरमागं देवपञ्चद स्वाहा श्रेणोदरात्ताग्रदाच्छावरन्दे विधानसर्वविद्यगणगुणासद स्वाहा अध्यवदत्तापदमदेव्यभिव अहेकस्यद्रवान्यमेन्द्रवास्य धान्यस्वाहा नमस्तेभ्याय स्वाहा आर्याय वार्याय स्वाहा नमः प्रदायाय उत्तरणाय स्वाहा नमः आर्याय स्वाहा नमः शिष्याय वेण्याय स्वाहा नमः शिवच्याय प्रवाक्याय स्वाहा नमः यज्ञाय प्रवच्याय स्वाहा नमः केवलाय क्षैराय स्वाहा नमः प्रवर्धनाय बलस्याय स्वाहा नमः घोष्याय कृत्याय स्वाहा नमः कार्त्याय परेशाय स्वाहा नामद्रनामे सुरेखायदराय नमदादेवे इच्छन्य सर्वराय विधानस्यादरद्रवेकौ स्वाहा मानव महान्तप्रवार मानवक्षेत्रमानक्षेवानवदे पितरमनमन्त्र दयामान सर्वान्द्रय स्वाहा मानसवेदनय मानवजमानवसैर्यः वीरामानद्रव वेदोवदे विष्णु धर्मदावेवे स्वाहा आराते गौर्णवरवरग्ने क्षेत्रिराजनो अस्तिरे स्व रक्षाधनविदब्रह्मदा शर्मेक्षवरा स्वाहा सति सदङ्गतवेवामृगणवेवात्मग्रं ओम पूर्णाद्रव्यदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नासनं समर्पयामि बालयोपाद्यं समर्पयामि स्योः अर्घ्यं समर्पयामि के आदमनीयं समर्पयामि उदारकस्नानं समर्पयामि धानान्तरं आदमनीयं समर्पयामि श्राद्धं अक्षरान् समर्पयामि ज्ञानवेदार्थम् अक्षरान् समर्पयामि श्रीगन्धं समर्पयामि कुङ्कुमलेपनं समर्पयामि पुष्पैः पूजयामि अग्ने नमः देवाय नमः दासने नमः विष्णुवत्तने नमः कर्मदत्तवेक्वाय ईश्वराय नमः जातवेदसे नमो नमः नानाविधपरमलवस्त्रपुष्पान् समर्पयामि धूमाग्रवन्दीपं दर्शयामि स्वाहा नमः नमर्को देवश्रीमेन्द्रं दन्तोदच्चनमं जामृतस्य स्वाहा पूर्णाद्रव्यदेवताभ्यो नमः सद्यस्कारावसरार्थं कदलीफलान् निवेदयामि ओम गणाय स्वाहा मनाय स्वाहा ज्ञानाय स्वाहा मानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि धातुमनीयं समर्पयामि पूर्णाद्रव्यदेवताभ्यो नमः ताम्बूलाय सर्वोपचारपूजार्थे अक्षरान् समर्पयामि ताम्बूलाय सर्वोपचारपूजा समर्पयामि द्वादशगृहीतेन आद्येन शतं पूरयित्वा ओम एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश एकादश द्वादश प्रान्मुखस्तिष्ठन् ओम सप्तदे अग्ने समिध सप्तरक्वा सप्तवदय सप्तराम प्रियानि सप्तहोत्र सप्तदातान् सप्तयानेन प्रणसाघृते न स्वाहा अग्नये सप्तव आसीनः अग्नये सप्तवदयं नमः ओम पूर्णाहुतिमुत्तमां जहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधोरिवं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति सांगाय सपरिवाराय सवाहनाय सायुधाय पुण्ययज्ञः पुरुषाय इमं पूर्णाहुतिं घोष्यामि नमः स्वाहा बोलो यज्ञेश्वर भगवान् की जय नमः पार्वती पतये हर हर महादेव हर ओम धारां धोरवरोमेधाराजनाय गदस्यवायेन नेषाता रामस्य लोके मन्नमानोपदिष्टः आद्यं धोतदेवाद्यन्ते तेन देवास्मै देववन्दे कामायमेव सोद्धारः कामानेव वन्देन् कामये तत्रानाकस्यान्नाद्यं वि वाजस्य पुतवस्य विदस्य कृतस्य सर्वस्य बोद्धाय यश्रियस्यान्दायनस्यान्दस्य भुवनस्य
भुवनस्याधिपतिश्च स्वाहा नमोगस्ताः सरस्वते नमोगस्ताः देवरवितः प्रासाभिः यज्ञेश्वराय नमः ध्यायालं हृदयत्पादने गन्धं समर्पयामि अमाकात्पादने पुष्पं समर्पयामि यं वायुस्तत्पादने धूपं समर्पयामि यं तेजस्तत्पादने दीपं समर्पयामि तम अमृतत्पादने अमृतोपहारनिवेदनम् अमृतमस्तोऽमृतस्य स्वाहा यज्ञस्वरूप यज्ञेश्वराय नमः आर्योपहारनिवेदयामि ओम प्राणाय स्वाहा वाणाय स्वाहा ओम ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि आरोपक्षालयामि आचमनीयं समर्पयामि ओम ईशानराय विद्महे लीलाय धीमहि तन्नो प्रचोदयात् दिव्य स्वर्ण मन्त्रपुष्पान् समर्पयामि सर्वोपचार पूजार्थे अक्षरान् समर्पयामि अनेन मया चरित अन्योन्य ब्राह्मण सहायेन संभविता द्रव्येन संभविता नियमेन यथाशक्ति महागणपति लक्ष्मी गणपदेवता सहित नवक्षत्र आदित्य नवग्रह देवता सहित मृत्युंजय देवता सहित वाराही देवता प्रगलामुखी देवता सहित प्रत्यंगिरा देवता सहित धूमावती देवता सहित कालभैरव देवता सहित श्रीरुद्र होमेन मृत्युंजय होमेन श्रीरुद्र होमेन भगवान सर्व महालक्ष्मी होमेन भगवान सर्वात्मं श्री यज्ञेश्वर सुप्रीनाथ यज्ञेश्वरार्पणमस्तु अपराधदास्यामि देहन्निकं मया दासोयजमामत्र क्षमस्व यज्ञेश्वर यज्ञेश्वराय नमः अपराध नमस्कारान् समर्पयामि स्वस्ति श्रद्धा मेधामिषः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन ओम नमः इति अपराध नमस्कारान् समर्पयामि ओम यज्ञेनज्ञवन्दविवाहस्तान्द्रमानकृतमान्यासन्न एकनाकं महिमानस्सनन्दे प्रपूर्वे सार्जासन्देवाः आवाहितं यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च